अथ चतुष्षष्टितमः सर्गः। सुग्रीवेणैव मुक्तस्तु हृष्टो दधिमुखः कपिः राघवम् लक्ष्मणम् चैव सुग्रीवम् चाभ्यवादयत्। स प्रणम्य च सुग्रीवम् राघवौ च महाबलौ वानरैः सहितः शूरैर्दिवमेवोत्पपातः। स यथैवागतः पूर्वम् तथैव त्वरितम् गतः निपत्य गगनाद्भूमौ तद्वनम् प्रविवेशः। स प्रविष्टो मधुवनम् ददर्श हरियूथपान् विमदानुद्धतान् सर्वान् मेहमानान् मधूदकम्। स तानुपागमद्वीरो बद्ध्वा करपुटाञ्जलिम् उवाच वचनम् श्लक्ष्णमिदम् हृष्टवदङ्गदम्। सौम्यरोषो न कर्तव्यो यदेभिः परिवारणम् अज्ञानाद्रक्षिभिः क्रोधाद्भवन्तः प्रतिषेधिताः। श्रान्तो दूरादनुप्राप्तो भक्षयस्व स्वकम् मधु युवराजस्त्वमीशश्च वनस्यास्य महाबला। मौर्ख्यात् पूर्वम् कृतो रोषस्तद्भवान् क्षन्तुमर्हति यथैव हि पिता ते भूत्पूर्वम् हरिगणेश्वरः तथा त्वमपि सुग्रीवो नान्यस्तु हरिसत्तमा। आख्यातम् हि मया गत्वा पितृव्यस्य तवानघा इहोपयानम् सर्वेषामेतेषाम् वनचारिणाम्। भवदागमनम् श्रुत्वा सहैभिर्वनचारिभिः प्रहृष्टो न तु रुष्टोऽसौ वनम् श्रुत्वा प्रदर्शितम्। प्रहृष्टो माम् पितृव्यस्ते सुग्रीवो वानरेश्वरः शीघ्रम् प्रेषय सर्वांस्तानिति होवाच पार्थिवः। श्रुत्वा दधिमुखस्यैतद्वचनम् श्लक्ष्णमङ्गदः अब्रवीत्तान् हरिश्रेष्ठो वाक्यम् वाक्यविशारदः। शङ्के श्रुतोऽयम् वृत्तान्तो रामेण हरियूथपाः अयम् च हर्षादाख्याति तेन जानामि हेतुना। तत्क्षमम् नेह न स्थातुम् कृते कार्ये परम् तपाः पीत्वा मधु यथा कामम् विक्रान्ता वनचारिणः। किम् शेषम् गमनम् तत्र सुग्रीवो यत्र वानरः सर्वे यथा माम् वक्ष्यन्ति समेत्य हरिपुङ्गवाः। तथास्मि कर्ता कर्तव्ये भवद्भिः परवानहम् नाज्ञापयितुमीशोऽहम् युवराजोऽस्मि यद्यपि अयुक्तम् कृतकर्माणो यूयम् दर्शयितुम् बलात्। ब्रुवतश्चाङ्गदस्यैवम् श्रुत्वा वचनमुत्तमम् प्रहृष्टमनसो वाक्यमिदमूचुर्वनौकसः। एवम् वक्ष्यति को राजन् प्रभुः सन्वानरर्षभा ऐश्वर्यमदमत्तो हि सर्वोऽहमिति मन्यते। तव चेदम् सुसदृशम् वाक्यम् नान्यस्य कस्यचित् सन्नतिर्हितवाक्याति भविष्यच्छुभयोग्यता। सर्वे वयमपि प्राप्तास्तत्र गन्तुम् कृतक्षणाः। स यत्र हरिवीराणाम् सुग्रीवः पतिरव्ययः त्वया ह्यनुक्तैर्हरिभिर्नैव शक्यम् पदात्पदम् क्वचिद्गन्तुम् हरिश्रेष्ठ ब्रूमः सत्यमिदम् तु ते। एवम् तु वदताम् तेषामङ्गदः प्रत्यभाषत साधु गच्छाम इत्युक्त्वा खमुत्पेतुर्महाबलाः उत्पतन्तमनूत्पेतुः सर्वे ते हरियूथपाः। कृत्वाकाशम् निराकाशम् यन्त्रोत्क्षिप्ता इवोपलाः अङ्गदम् पुरतः कृत्वा हनूमन्तम् च वानरम् तेऽम्बरम् सहसोत्पत्य वेगवन्तः प्लवङ्गमाः। विनदन्तो महानादम् घनावातेरिता यथा अङ्गदे समनुप्राप्ते सुग्रीवो वानरेश्वरः उवाच शोकसन्तप्तम् रामम् कमललोचनम्। समाश्वसि हि भद्रम् ते दृष्टा देवी न संशयः नागन्तुमिह शक्यम् तैरतीतसमयैरिह। अङ्गदस्य प्रहर्षाच्च जानामि शुभदर्शना न मत्सकाशमागच्छेत् कृत्ये हि विनिपातिते। युवराजो महाबाहुः प्लवतामङ्गदो वरः यद्यप्यकृतकृत्यानामीदृशः स्यादुपक्रमः भवेत्तु दीनवदनो भ्रान्तविप्लुतमानसः। पितृपैतामहम् चैतत्पूर्वकैरभिरक्षितम् न मे मधुवनम् हन्याददृष्ट्वा जनकात्मजाम्।
कौसल्या सुप्रजा रामसमाश्वसिः सुव्रता दृष्टा देवी न सन्देहो न चान्येन हनूमता न ह्यन्यः कर्मणो हेतुः साधनेऽस्य हनूमतः हनूमतीह सिद्धिश्च मतिश्च मतिसत्तमा व्यवसायश्च शौर्यम् च श्रुतम् चापि प्रतिष्ठितम् जाम्बवान् यत्र नेता स्यादङ्गदश्च हरीश्वरः हनूमांश्चाप्यधिष्ठाता न तत्र गतिरन्यथा मा भूश्चिन्ता समायुक्तः सम्प्रत्यमितविक्रमा यदा हि दर्पितोदग्राः सङ्गताः काननौकसः नैषामकृतकार्याणामीदृशः स्यादुपक्रमः वनभङ्गेन जानामि मधूनाम् भक्षणेन च ततः किल किला शब्दम् शुश्रावासन्नमम्बरे हनूमत्कर्म दृप्तानाम् न दताम् काननौकसा किष्किन्धामुपयातानाम् सिद्धिम् कथयतामिव ततः श्रुत्वा निनादम् तम् कपीनाम् कपिसत्तमः आयताञ्चितलाङ्गूलः सोऽभवद्धृष्टमानसः आजग्मुस्तेऽपि हरयो रामदर्शनकाङ्क्षिणः अङ्गदम् पुरतः कृत्वा हनूमन्तम् च वानरम् तेऽङ्गदप्रमुखा वीराः प्रहृष्टाश्च मुदान्विताः निपेतुर्हरिराजस्य समीपे राघवस्य च हनूमांश्च महाबाहुः प्रणम्य शिरसा ततः नियतामक्षताम् देवीम् राघवाय न्यवेदयत् दृष्टा देवीति हनुमद्वदनादमृतोपमम् आकर्ण्यवचनम् रामो हर्षमापसलक्ष्मणः निश्चितार्थम् ततस्तस्मिन् सुग्रीवम् पवनात्मजे लक्ष्मणः प्रीतिमान् प्रीतम् बहुमानादवैक्षत प्रीत्या च परयोपेतो राघवः परवीरः बहुमानेन महता हनूमन्तमवैक्षत इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे 64तमः सर्गः।